अथ श्रीकूष्माण्ड स्तोत्रम्। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीम्। भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनाचारुचिबुकां कान्तकपोलां तुगं कुचां कोमलाङ्गी स्मेरमुखी श्रीकण्ठी निम्ननाभिनितम्बनीं। दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशनीं जयदा धनदा दात्री कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी देवी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणीं परमानन्दमयी देवी कूष्माण्डे प्रणमाम्यहम्। हसरै मे शिरः पातु कूष्माण्डे भवनाशिनीं हसलकरीं नेत्रे च हसरौश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कूं बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीम्। भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनाचारुचिबुकां कान्तकपोलां तुगं कुचां। कोमलाङ्गी स्मेरमुखी श्रीकण्ठी निम्ननाभिनितम्बनीम्। दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशनीं जयदा धनदा दात्री कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी देवी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणीं परमानन्दमयी देवी कूष्माण्डे प्रणमाम्यहम्। हसरै मे शिरः पातु कूष्माण्डे भवनाशिनीं हसलकरीं नेत्रे च हसरौश्च ललाटकम्। कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कूं बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीं। भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनाचारुचिबुकां कान्तकपोलां तुगं कुचां कोमलाङ्गी स्मेरमुखी श्रीकण्ठी निम्ननाभिनितम्बनीं। दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशनीं जयदा धनदा दात्री कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी देवी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणीं परमानन्दमयी देवी कूष्माण्डे प्रणमाम्यहम्। हसरै मे शिरः पातु कूष्माण्डे भवनाशिनीं हसलकरीं नेत्रे च हसरौश्च ललाटकम्। कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कूं बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां। कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीम्। भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनाचारुचिबुकां कान्तकपोलां तुगं कुचां कोमलाङ्गी स्मेरमुखी श्रीकण्ठी निम्ननाभिनितम्बनीं। दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशनीं जयदा धनदा दात्री कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी देवी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणीं परमानन्दमयी देवी कूष्माण्डे प्रणमाम्यहम्। हसरै मे शिरः पातु कूष्माण्डे भवनाशिनीं हसलकरीं नेत्रे च हसरौश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कूं बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीम्। भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनाचारुचिबुकां कान्तकपोलां तुगं कुचां कोमलाङ्गी स्मेरमुखी श्रीकण्ठी निम्ननाभिनितम्बनीं। दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशनीं। जयदा धनदा दात्री कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी देवी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणीं परमानन्दमयी देवी कूष्माण्डे प्रणमाम्यहम्। हसरै मे शिरः पातु कूष्माण्डे भवनाशिनीं हसलकरीं नेत्रे च हसरौश्च ललाटकम्। कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कूं बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीं। भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनाचारुचिबुकां कान्तकपोलां तुगं कुचां कोमलाङ्गी स्मेरमुखी श्रीकण्ठी निम्ननाभिनितम्बनीं। दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशनीं जयदा धनदा दात्री कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी देवी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणीं परमानन्दमयी देवी कूष्माण्डे प्रणमाम्यहम्। हसरै मे शिरः पातु कूष्माण्डे भवनाशिनीं हसलकरीं नेत्रे च हसरौश्च ललाटकम्। कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कूं बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै नमस्तस्यै। नमस्तस्यै नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कूष्माण्डायशस्विनीं भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनाचारुचिबुकां कान्तकपोलां तुगं कुचां कोमलाङ्गी स्मेरमुखी श्रीकण्ठी निम्ननाभिनितम्बनीं दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशनीं जयदा धनदा दात्री कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी देवी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणीं परमानन्दमयी देवी कूष्माण्डे प्रणमाम्यहम्। हसरै मे शिरः पातु कूष्माण्डे भवनाशिनीं हसलकरीं नेत्रे च हसरौश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिग्विदिक्षु सर्वत्रैव कूं बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कूष्माण्डायशस्विनीं भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनाचारुचिबुकां कान्तकपोलां तुगं कुचां कोमलाङ्गी स्मेरमुखी श्रीकण्ठी निम्ननाभिनितम्बनीं दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशनीं जयदा धनदा दात्री कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी देवी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणीं परमानन्दमयी देवी कूष्माण्डे प्रणमाम्यहम्। हसरै मे शिरः पातु कूष्माण्डे भवनाशिनीं हसलकरीं नेत्रे च हसरौश्च ललाटकम्। कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कूं बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीं। भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनाचारुचिबुकां कान्तकपोलां तुगं कुचां कोमलाङ्गी स्मेरमुखी श्रीकण्ठी निम्ननाभिनितम्बनीं। दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशनीं जयदा धनदा दात्री कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी देवी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणीं परमानन्दमयी देवी कूष्माण्डे प्रणमाम्यहम्। हसरै मे शिरः पातु कूष्माण्डे भवनाशिनीं हसलकरीं नेत्रे च हसरौश्च ललाटकम्। कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कूं बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीं भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनाचारुचिबुकां कान्तकपोलां तुगं कुचां कोमलाङ्गी स्मेरमुखी श्रीकण्ठी निम्ननाभिनितम्बनीं दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशनीं जयदा धनदा दात्री कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी देवी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणीं परमानन्दमयी देवी कूष्माण्डे प्रणमाम्यहम्। हसरै मे शिरः पातु कूष्माण्डे भवनाशिनीं हसलकरीं नेत्रे च हसरौश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिग्विदिक्षु सर्वत्रैव कूं बीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीं भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गा त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनाचारुचिबुकां कान्तकपोलां तुगं कुचां कोमलाङ्गी स्मेरमुखी श्रीकण्ठी निम्ननाभिनितम्बनीं दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशनीं जयदा धनदा दात्री कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी देवी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणीं। परमानन्दमयी देवी कूष्माण्डे प्रणमाम्यहम्। हसरै मे शिरः पातु कूष्माण्डे भवनाशिनीं। हसलकरीं नेत्रे च हसरौश्च ललाटकम्। कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा। पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कूं बीजं सर्वदावतु।